नारायण पूजा। अद्य पूर्वोक्त एवं गुण विशेषण विशिष्टायाम् अस्याम् तिथौ नक्षत्रे राशौ जातस्य शर्मणः मम सकुटुम्बस्य समस्त दुरितोपशमन सर्वापत्शान्तिपूर्वक सकलमनोरथसिद्ध्यर्थं यथाशक्ति सत्यनारायण पूजां करिष्ये। पुष्पाक्षतान् गृहीत्वा नीलवर्णं पीतवस्त्रं ध्यायेत् श्रीवत्सभूषितम् गोविन्दं गोकुलानन्दं ब्रह्माद्यैरपि पूजितम्। श्रीसत्यनारायणस्वामिने नमः। ध्यायामि। आवाहये गुणातीतं सत्यनारायणं प्रभुं लोकनाथं त्रिलोकेशं कौस्तुभाभरणं हरिम्। श्रीसत्यनारायणस्वामिने नमः। आवाहयामि। अथ प्राणप्रतिष्ठा। ॐ अस्य श्रीप्राणप्रतिष्ठा महामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः ऋग्यजुस्साम अथर्वाणि छन्दांसि सकलजगत्सृष्टिस्थितिसंहारकारिणी प्राणशक्तिः परा देवता। आं बीजं ह्रीं शक्तिः क्रों कीलकं प्राणप्रतिष्ठापने विनियोगः। आं अङ्गुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। क्रों मध्यमाभ्यां नमः। आं अनामिकाभ्यां नमः। ह्रीं कनिष्ठिकाभ्यां नमः। क्रों करतलकरपृष्ठाभ्यां नमः। आं हृदयाय नमः। ह्रीं शिरसे स्वाहा। क्रों शिखायै वषट्। आं कवचाय हुं। ह्रीं नेत्रत्रयाय वौषट्। क्रों अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। रक्ताम्बोधिस्तवोल्लसदरुणसरोजादिरूढाकराब्जैः पाशं गोदण्डमीक्षूद्भवमणिगुणमभ्यङ्कुशं पञ्चबाणान् बिभ्राणाश्रुकपालं त्रिनयनलसितापीनवक्षोरुहाढ्या देवी बालार्कवर्णा भवतु सुखकरी प्राणशक्तिः पराणः। ॐ आं ह्रीं क्रों क्रों ह्रीं आं अं यं रं लं वं शं शं सं हं लं क्षं अह हंसः सोऽहं सोऽहं हंसः। अस्यां मूर्तौ जीवस्तिष्ठतु। अस्यां मूर्तौ सर्वेन्द्रियाणि वाङ्मनस्त्वच्चक्षुश्रोत्रजिह्वाघ्राणवाक्पाणिपादपायूपस्थानि इहागत्य स्वस्ति सुखं चिरं तिष्ठन्तु स्वाहा। आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव सुप्रीतो भव सुप्रसन्नो भव सुमुखो भव वरदो भव। प्रसीद प्रसीद। स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकम् तावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु।